जम्बुकः काकः च। कश्चित् जम्बुकः आसीत्। सः नितरां बुभुक्षितः। सः सर्वत्र आहारार्थम् अभ्रमत्, किन्तु किमपि न प्राप्तवान्। जम्बुकः वृक्षे वायसं दृष्टवान्। वायसस्य त्रोटौ एकः अपूपः आसीत्। कथम् अपूपं लब्धुं शक्नोमि? जम्बुकः उपायम् अचिन्तयत्। सः वायसम् अवदत्, भो मित्रक, तव रूपम् अत्यन्तं सुन्दरं। तव शब्दः अपि आनन्ददायकः एव। अहं तव गीतम् आकर्णयितुम् अभिलषामि, कृपया आलप इति। जम्बुकस्य कथनेन काकः गर्वान्वितः अभवत्। सः का का इति तारस्वरेण गातुम् आरभत। तस्य वदनात् अपूपः अधः पतितः। जम्बुकः सहसा अपूपम् आदाय ततः अधावत्। नष्टापूपः वायसः तृप्तः अभवत्।